स्तोत्रस्त्रजं तव जिनेन्द्रगुणैरिपत्तां भक्त्या मया विविधवर्णविचित्रपुष्पां दत्ते जनो यः किंट गतामजस्रं तमानतुङ्गमवशासमुपैति लक्ष्मी तमानतुङ्गमवशासमुपैति लक्ष्मी। ॐ ह्रीं अर्हं नमो सवसाहूनं महदि महावीर वड्डमान बुद्धिरुसीनं ह्रौं ह्रौं नमः स्वाहा। ॐ रां ह्रीं रूं रौं रसियावसा रां स्वाहा। ॐ नमो ब्रह्मचारिणस्य अटारय सहस्रशीलाङ्गरधारिणीभ्यो नमो नमः स्वाहा। उदकचन्दन तण्डुलपुष्पके चरुसुदीपसुधूपबलार्घके धवलमङ्गलगानरवाङ्कुले जिनग्रहे जिननाथमहन्यजे। ॐ ह्रीं श्रीं क्लीं ऐं रं भक्तामरेन्द्राधिपति आदिनाथ तीर्थंकर परमजन देवाय दिव्य महा जलादि महा अर्घ्यं निर्वपामि स्वाहा। शान्तिं शान्तिदारां दिव्य पुष्पाञ्जलिं सुपीत स्वाहा।